वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते सर्वेभ्यः भवद्भ्यः हार्दं स्वागतं व्याहरामः। मम नाम जे रामकृष्णः इति तिरुपतिस्थ राष्ट्रीय संस्कृत विद्यापीठस्य व्याकरण विभागे आचार्योऽस्मि। सम्प्रति लघुशब्देन्दुशेखरे स्त्री प्रत्यय अविभाव प्रकरणं समाश्रित्य दशमपत्रे पाठः प्रचलति। तत्र अद्य अजाद्यतष्टाप् इति सूत्रार्थविचारः तथा शूद्राचा महत्पूर्वा जातिः इति वार्तकविचारश्च पाठे भविष्यति। अस्य पाठस्य मुख्याः अंशाः भवन्ति यथा प्रस्तावना, उपोद्घातः, प्रत्ययविधौ पञ्चम्याः युक्तत्वम् इति शङ्का, तस्याः शङ्कायाः निवृत्तिः, अनुपसर्जनाधिकारेण स्त्रीप्रत्ययेषु तदन्तग्रहणं, सूत्रोदाहरण विवरणं, शूद्राचा महत्पूर्वा जातिः इति वार्तिकस्य व्याख्यानं, पाठस्य सारः इत्येते अंशाः अत्र प्रधानतया विचार्यन्ते। अतीते पाठे अजाद्यतष्टाप् इति सूत्रस्य लघुव्याख्यानं कृतम्। अदन्तत्वादेव सिद्धे अजाद्युक्तेः प्रयोजनं, पञ्चाजी इत्यत्र टाप् प्रत्ययस्य वारणं, संभस्त्राजन शनिपिण्डेभ्यः फलात्, सदच् काण्डप्रादशदेकेभ्यः पुष्पात्, शूद्राचा महत्पूर्वा जातिः, मूलान्नयः इति वार्तिकचतुष्टय व्याख्यानम्। अतः इति वर्णग्रहणेन येन विधिस्तदन्तस्य इति सूत्रानुसारेण तदन्तविधिः, टाबादीनां स्त्रीत्वद्योतकत्वम्, अतएव व्यावक्रोशी इत्यत्र प्रत्ययत्रयस्य प्रवृत्तिः, व्यतिलुनीत इत्यत्र निर्बद्धं सुबद्धं भवति इति न्यायस्य प्रस्तावना इत्येते अंशाः अतीते पाठे प्रस्तुताः। सम्प्रति अद्यतने पाठे प्रत्ययविधौ पञ्चम्याः युक्तत्वमिति शङ्का, अस्याः शङ्कायाः निराकरणं, पञ्चम्यन्तत्वे पञ्चाजी इत्यत्र टाबापत्तिप्रदर्शनं, तन्निवारणं, स्त्रियाम् इति अजादीनामेव विशेषणम् इति शङ्कायाः निवृत्तिः, संभस्त्राजन शनिपिण्डेभ्यः फलात् इति वार्तिकविहित रूपाणां सिद्धिप्रकारः, शूद्राचा महत्पूर्वा जातिः इति वार्तकविचारः, अन्ते पाठस्य सारः इत्येते अंशाः अद्यतने पाठे प्रस्तोष्यन्ते। अत्र शेखरकाराः ननु प्रत्ययविधौ पञ्चम्याः युक्तत्वेन अजादिभ्यष्टाप् स्त्रीत्वे द्योत्ये इत्यर्थ एव उचितः। स्त्रीत्वञ्च प्रत्यासत्या प्रकृत्यर्थनिष्ठमेव इत्यतः अजादिभिरिति व्याख्यानात् एतत् षष्ठ्यन्तमिति भावः। पूर्वं मया भवत्सु सूचितं वर्तते, सिद्धान्तकौमुद्याः व्याख्यानभूतोऽयं ग्रन्थः लघुशब्देन्दुशेखरः इति। तत्र सिद्धान्तकौमुद्यां स्त्रीप्रत्ययप्रकरणे यानि यानि वाक्यानि दीक्षितमहाशयेन प्रयुक्तानि तेषां वाक्यानाम् अत्र अर्थविचारः क्रियते। तत्र अजाद्यतष्टाप् इति सूत्रव्याख्यावसरे सिद्धान्तकौमुद्याम् उक्तम् अजादिभिः स्त्रीत्वस्य विशेषणान्नेह इति। तदधिकृत्य सम्प्रति नागेशोपाध्यायाः व्याख्यानं विदधानाः सन्ति। अत्र प्रश्नः अस्ति, प्रत्ययः परश्च इति द्वे अधिकारसूत्रे स्तः। नाम प्रत्ययः सर्वदा परः एव भवति इति तदर्थः। अत्र परशब्दः दिग्वाचकः, तेन अन्यारादितरर्थे दिक्शब्दाञ्चूत्रपदा जाहि युक्ते इति सूत्रेण दिग्योगे नाम दिग्वाचकशब्देन योगे पञ्चमीविभक्तिः प्रवर्तते। यथा पूर्वो ग्रामात्, पूर्वशब्दः दिग्वाचकः, तद्योगे अन्यारादितिना सूत्रेण तत्र ग्रामशब्दात् पञ्चम्यां ग्रामात् इति भवति, पूर्वो ग्रामात् इति। टाप् परः इति हेतोः टाप् कुत्र भवति इत्युक्ते परः भवति।
कस्मात् परः इत्येवं रीत्या पञ्चम्याः तत्र आकाङ्क्षा भवति। तथा च सूत्रार्थः कथं भवेत्? अजादिभ्यः अकारान्ताच्च स्त्रियां टाप् स्यात् इत्येवं रीत्या अर्थः वर्णनीयः। किन्तु सिद्धान्तकौमुद्यां तथा नास्ति। अजादीनाम् अकारान्तस्य च इत्येवं रीत्या षष्ठ्यन्ततया अर्थवर्णनं दृश्यते। कथमिदं सङ्गच्छते? यतो हि टाप् इति प्रत्ययः प्रत्ययश्चेत् परः भवति। परशब्दः दिग्वाचक इति हेतोः अन्यारादिसूत्रेण पञ्चम्याम् अजादिभ्यः एवम् अकारान्ताच्च प्रातिपदिकात् टाप् प्रत्ययः इत्येवं रीत्या वर्णनीये सति अजादीनाम् अकारान्तस्य इति षष्ठ्यन्ततया अर्थवर्णनं कथम्? किञ्च प्रातिपदिकात् इति अधिकारेण पञ्चम्यन्तत्वमेव युक्तम्। स्त्रियाम् इत्यधिकारेण स्त्रीत्वं प्रकृत्यर्थनिष्ठमेव भवति। अतः एताभ्यां द्वाभ्यां हेतुभ्याम् अत्र पञ्चम्यन्ततया एव अर्थः वर्णनीयः। कथं षष्ठ्यन्तत्वेन अर्थः वर्णितः इति प्रष्टुः आशयः। तत्र समाधानमुच्यते। अजादि इति स्त्रीत्वस्य विशेषणम्, अत एव पञ्चाजी इत्यत्र न टाप्। नाम आदौ पञ्चाजी इत्यत्र प्रक्रियां किञ्चित् पश्यामः। पञ्चानाम् अजानां समाहारः इत्यस्मिन्नर्थे पञ्चन् आम् अज आम् इत्यवस्थायां तद्धितार्थोत्तरपदसमाहारे च इति सूत्रेण तत्पुरुषसमासः भवति। ततः संख्यापूर्वोद्युगुः इति सूत्रेण अस्य तत्पुरुषस्य द्विगुसंज्ञापि भवति। ततः यदा समासः कृतः समासे कृते सति कृतद्धितसमासाश्च इति सूत्रेण प्रातिपदिकसंज्ञायां सुपो धातुप्रातिपदिकसूत्रेण सुब्लुक् भवति। अनन्तरम् इदानीं वर्तते पञ्चन् अज नलोपः प्रातिपदिकसूत्रेण नकारस्य लोपे सवर्णदीर्घे च पञ्चाज इति वर्तते। इदानीम् अकारान्तोत्तरपदः द्विगुः स्त्रियाम् इष्टः इति भाष्यकाराणां वचनं। नाम यः द्विगुसमासः अकारान्तोत्तरपदकः भवति प्रकृते पञ्चाज इति वर्तते। अयं द्विगुसमासः इति पूर्वं निवेदितम्। एवम् अज इति अकारान्तम् उत्तरपदं वर्तते। अयं स्त्रीलिङ्गे एव प्रयोक्तव्यः इति वर्तते। अतः अकारान्तोत्तरपदः द्विगुः स्त्रियामिष्टः इति वचनेन अत्र स्त्रीत्वं वक्तव्यम्। इदानीं स्त्रीत्वं यदा उच्यते अज इति अकारान्तं वर्तते इति हेतोः अजाद्यतष्टाप् इति सूत्रेण टाप् प्रत्ययः प्राप्नोति। किन्तु अजादीनाम् अकारान्तस्य च वाच्यम् इति स्त्रीत्वम् इत्येवं रीत्या षष्ठ्यन्ततया अर्थस्वीकारेण अत्र टाप् प्रत्ययः वार्यते। यदि पञ्चम्यन्तत्वेन अर्थः स्वीक्रियते चेत् अवश्यं टाप् स्यात्। अत्र कथं वार्यते? अजशब्दः अस्त्येव किल इति चेत् अत्र पञ्चानाम् अजानां समाहारः इत्युक्ते पुमजानाम् इत्यर्थः विवक्षणं। पुमांसः ये अजाः तेषां पञ्चानां समाहारः। अतः अजशब्दः स्त्रियां नास्ति। एतावता पुमजानाम् अत्र विवक्षणेन एतेषाम् अजानां पुंस्त्वात् स्त्रीत्वाभावेन समाहारनिष्ठमेव स्त्रीत्वम् अत्र वर्तते, न तु अजनिष्ठम्। एतावता षष्ठ्यन्ततया अर्थविवरणेन कथमर्थः ज्ञातः इत्युक्ते अजादीनाम् अकारान्तस्य च वाच्यम् इति स्त्रीत्वम्। इदानीं केवलम् अजा एडक अश्वा चडक तत्र वर्तते। प्रकृते किं जातं? यद्यपि समाहारः स्त्रीलिङ्गे वर्तते न तु अजशब्दार्थः स्त्रियां वर्तते हेतोः अत्र टाप् प्रत्ययः वार्यते। टाप् प्रत्ययवारणे सति
द्विगोः इति सूत्रेण अदन्तात् द्विगोः स्त्रिया ङीप् स्यात् इति सूत्रेण तत्र ङी प्रत्ययः प्रवर्तते। अत एव अजादिभिः स्त्रीत्वस्य विशेषणान्नेह पञ्चाजी इत्युक्तं सिद्धान्तकौमुद्यां भट्टोजीदीक्षितमहाशयैः। अजादिभिः स्त्रीत्वस्य विशेषणात् नाम यत्र अजादयः शब्दाः स्त्रियां भवन्ति तदानीमेव यत्र तु अजशब्द घटितः समुदायः यदा स्त्रियां वर्तते तदानीं तु तत्र टाबादयः न प्रवर्तन्ते इति दीक्षितमहाशयानाम् आशयः इति नागेशोपाध्यायाः विवृण्वन्ति। अन्यत्र तु स्त्रियाम् इति तदन्तस्यापि विशेषणं व्याख्यानादेव एवञ्च पञ्चसुत्वानः यस्यां सा पञ्चसुत्वरीत्येव। अत्र अन्यत्र तु स्त्रियामिति तदन्तविशेषणं व्याख्यानादेव इति नाम अजाद्यतष्टाप् इत्यत्र तु अजादिशब्दनिष्ठं यत् स्त्रीत्वम् इत्येवं रीत्या अर्थः वर्णितः। अन्यत्र सूत्रेषु तु तदन्तस्य इदं विशेषणं भवति स्त्रियाम् इति। अत्र व्याख्यानात् इत्युक्तं नागेशोपाध्यायैः। अन्यत्र तु स्त्रियामिति तदन्तस्यापि विशेषणं व्याख्यानादेव। किमदं व्याख्यानम् इति चेत् अनुपसर्जनसूत्रारम्भसामर्थ्यरूपात् व्याख्यानात् इत्यर्थः। इदानीं तत्रत्यः अंशः नाम अनुपसर्जनात् सूत्रविषयकः अंशः किञ्चिदेव अत्र प्रस्तोतव्यः अस्ति। अनुपसर्जनात् इत्यधिकारसूत्रम्। उपसर्जनं नाम अप्रधानम् इत्यर्थः। अनुपसर्जनं नाम प्रधानम् इत्यर्थः। नाम इदम् अधिकारसूत्रं भवति अनुपसर्जनादिति। इतः परं वक्ष्यमाणाः प्रत्ययाः ङीबादयः प्रत्ययाः अनुपसर्जनादेव प्रातिपदिकात् भवन्ति न तु उपसर्जन प्रातिपदिकात् इति तदर्थः। यथा टिड्ढाणै द्वयस च दग्घनै मात्र च तयपुटकुटैकै क्वरपः इति सूत्रम्। अत्र टिदाद्यन्तात् अदन्तात् प्रातिपदिका स्त्रिया ङीप् स्यात् इति उदाहरणम्। अत्र प्रक्रिया जागरूकतया श्रोतव्या अनुसरणीय। अत्र टिदन्तस्य उदाहरणं भवति कुरुचरी इति। कथम् इत्युक्ते कुरुषु चरति या स्त्री इत्यस्मिन्नर्थे कुरु इत्यधिकरणोपपदपूर्वकात् चरगतौ इत्यस्मात् धातोः चरेष्टः इति सूत्रेण ट प्रत्ययः विधीयते। टकारसर्वमन्दलोपे कुरुचर अ कुरुचर। इदानीम् अयं कीदृशः वर्तते इत्युक्ते टिदन्तं प्रातिपदिकं। कुतः टा इति प्रत्ययः टिदस्ति अतः कुरुचर इति टिदन्तमिति प्रातिपदिकमिति हेतोः टिड्ढाणै टित् यत् प्रातिपदिकं भवति अदन्तं च भवति। कुरुचर इति टिदन्तं भवति अकारान्तं च भवति। अतः अनेन सूत्रेण ङी प्रत्यये कृते कुरुचर ई यचुभम् इति सूत्रेण भसंज्ञाम् आश्रित्य यस्य इति सूत्रेण कुरुचर इत्यत्र अकारस्य लोपे सति कुरुचर ई कुरुचरी इति प्रक्रिया। इदानीम् अनुपसर्जनसूत्रारम्भस्य प्रयोजनम् इतः परं विचारणीयं वर्तते। इदम् अधिकारसूत्रं किमर्थम् इत्युक्ते बहुकुरुचरा इत्यत्र ङीब् वारणार्थम्। उपसर्जने ङीब् वारणार्थं। कथमत्र प्रक्रिया इत्युक्ते बहवः कुरुचराः यस्यां नगर्यां सा इत्यस्मिन्नर्थे बहुकुरुचर जागृते श्रूयताम्। तत्र उद्देशं किं वर्तते बहुचर इत्यपि टिदन्तं भवति। तेन कुरुचरी इत्यत्र यथा ङी प्रत्ययः प्रवृत्तः बहुकुरुचर इत्यस्मादपि ङी प्रत्ययः प्राप्नोति। तद्वारणार्थम् अनुपसर्जनात् इत्युक्ते टिदन्तं यत् अनुपसर्जनम् इत्युक्ते बहुकुरुचर इति समुदाये कुरुचर इति टिदन्तं वर्तते। तच्च नाम अत्र समुदाये टिदन्तस्य अप्राधान्यमेव वर्तते। कुरुचर शब्दार्थस्य अप्राधान्यं नाम उपसर्जनत्वम्। अनुपसर्जनत्वं तु नास्ति इति हेतोः अत्र ङी प्रत्ययः न भवति। तत्र अदन्तत्वात् टा प्रत्यये कृते बहुकुरुचर इति भवति इति। अत्र पुनरपि विचारणीयं। वस्तुतः
बहवः कुरुचराः यस्यां नगर्यां सा बहुकुरुचरा इत्यत्र अयं बहुव्रीहि समासः। बहुव्रीहि समासे अन्यपदार्थस्यैव प्राधान्यं तथा च कुरुचरशब्दार्थस्य प्राधान्यमेव नास्ति। यदा प्राधान्यं नास्ति नाम अप्राधान्यं यदा वर्तते ङीपः प्रसङ्गे एव नास्ति। प्रसङ्गस्य अभावे तत्र ङी प्रत्ययः प्राप्नोति इति तद्वारणार्थमयम् अधिकारः इति कथनं व्यर्थम्। अनया रीत्या इदम् अधिकारसूत्रं व्यर्थं सत् किं ज्ञापयति इत्युक्ते स्त्रीप्रत्ययप्रकरणे तदन्तस्य ग्रहणं वर्तते इति। तेन किं भवति कुरुचरशब्दात् तिदन्तत्वमाश्रितः ङी प्रत्ययः प्रवृत्तः। एवं बहुकुरुचर इति तिदन्तान्तस्यापि अदन्तत्वम् एवं प्रातिपदिकत्वं च आश्रित्य ङी प्रत्यये प्राप्ते तद्वारणार्थम् अनुपसर्जनाधिकारः आवश्यकः इति तस्य अधिकारस्य सार्थक्यं सिद्ध्यति। वस्तुतस्तु प्रत्ययग्रहणपरिभाषया कुरुचर इति एव तिदन्तं। कुतः इत्युक्ते प्रत्ययग्रहणे यस्मात् स विहितः तदादेस्तदन्तस्य च ग्रहणम् इति। प्रत्ययग्रहणे ट इति प्रत्ययस्य ग्रहणे यस्मात् स विहितः इत्युक्ते कुरु इति सप्तम्यन्तोपपदपूर्वकात् चरधातोर्विहित इति हेतोः प्रत्ययग्रहणे यस्मात् स विहितः नाम कुरु उपपदपूर्वक चरधातुर्विहितः तदाति तदन्तं तिदन्तं भवति इत्युक्ते कुरुचर इत्येव तिदन्तं भवति। बहुकुरुच इति शब्दस्य तिदन्तत्वमेव नास्ति। अतः ङीपः प्राप्त्य अधिकारः नावश्यकः। अयं व्यर्थः सन् स्त्रीप्रत्ययेषु तदन्तविधिं ज्ञापयति। अत एव अन्यत्र फलं दर्शनीयं। यत्किमपि शास्त्रे ज्ञाप्यते चेत् व्यर्थं सत् इदं ज्ञापयति इत्युक्ते फलं प्रदर्शनीयम्। अत एव धीवरी अतिधीवरी इत्यत्र ङी प्रत्ययः सिद्ध्यति। कथमित्युक्ते वनोरच इति सूत्रं। वन्नन्तात् तदन्तात् च प्रातिपदिका स्त्रियां ङीप् स्यात् रश्च अन्तादेशः। यथा धीवन् इति वर्तते वन्नन्तमिदं तत्र वस्तुतः वृण्येभ्योगिमिति सूत्रेण ङी प्रत्ययः भवति। तत्संयोगेन वनोरच इति सूत्रेण नकारस्य स्थाने रेफादेशस्य कृते धीवरी इति वन्नन्तात् ङीप्। इदानीम् अनुपसर्जनाधिकारेण स्त्रीप्रत्ययप्रकरणे तदन्तविधि ज्ञापनात् धीवन् शब्दात् यथा ङीप् रादेशः इति कार्यद्वयम् अतिधीवन् इत्यत्रापि इदं कार्यद्वयं प्रवर्तते तेन अतिधीवरी इति। एवं बहुकुरुचरा इत्यत्रापि तदन्ते ङी प्रत्यये प्राप्ते तद्वारणाय अयम् अधिकारः। तद्रीत्या पञ्चाजी इत्यत्रापि समाहारस्त्रीत्वस्य प्राधान्यं वर्तते न तु अजशब्दार्थस्य इति तत्र टा प्रत्ययः न प्रवर्तते। एवं स्थिते पञ्चसुत्वरी इति। पञ्चसुत्वानः यस्यां नगर्यां सा इत्यस्मिन् अर्थे शुय् अभिशवे इति धातुः। तस्य धातोः धात्वादेशः इति सूत्रेण शकारस्य स्थाने सादेशे ञकारस्य बन्धलोपे सु इत्यस्मात् सुयजोर् वनिप् इति सूत्रेण वनिप् प्रत्ययः तत्र ङकार पकारयोः इकारस्य च इत्संज्ञायां वन् मात्रं तिष्ठति। सु वन् ह्रस्वस्य पिति कृततुक्। यतोहि वनिप् प्रत्ययः पिदस्ति सु इति ह्रस्वान्तं वर्तते हेतोः अत्र तुगागमे कृते सुत्वन् इति भवति। अत्र कृदन्तत्वं वर्तते वनिप् इति कृत् प्रत्ययः तेन कृदन्तसमासस्य प्रातिसंज्ञा। ततः जस् प्रत्यये सति सुत्वन् जस् सुनपुंसकस्य इति सूत्रेण सर्वनामस्थानसंज्ञा तेन सर्वनामस्थाने च स्मृतिसूत्रणबुधायाः दीर्घे सुत्वान् अस् अनन्तरं योजने स सुत्वानः इति। लब्धानुज्ञः समावृत्तः सुत्वात्वभिषवे कृते इति। कृत अवभृतस्नानः सुत्वा इति व्यवह्रियते। अत्र बहुव्रीहौ वनोरचा इति सूत्रेण ङी रेफादेशो च प्रवर्तेते। वन्नन्ते सुत्वरी इत्यत्र इव वन्नन्तान्तेऽपि अतिसुत्वरी इत्यत्र ङी। एतावता अनुपसर्जनाधिकारस्य प्रयोजनद्वयं वर्णितं। कथं धीवरी अतिधीवरी एवमेव सुत्वरी अतिसुत्वरी इत्यत्रापि तदन्तेऽपि इदं भवति इति। पञ्चाजी इति अजादिभिः स्त्रीत्वस्य विशेषणान्येह पञ्चाजी इति कौमुदी।
पंचानाम् अजानां समाहारः इति द्विगौ अकारान्तोत्तरपदः द्विगुः स्त्रियामिष्ट इति स्त्रीत्वे द्विगो इति सूत्रेण त्रङीप् अजादिभ्य इति व्याख्याने अमहत्पूर्वग्रहणेन अनुपसर्जनाधिकारेण च वनोर्चा इत्यत्र इव अत्रापि तदन्तविधि सम्भवः इति भावः इति। नाम इतः पूर्वं सिद्धान्तकौमुद्यनुसारेण या प्रक्रिया उक्ता सैव प्रक्रिया अत्र शेखरकारे अपि वर्णिता इति हेतोः आशयः अत्र सुस्पष्टः वर्तते इति। पञ्चाजी इत्यत्र टापः प्रसङ्ग एव नास्ति इति इदानीं शङ्का क्रियते। तस्याः शङ्कायाः निवृत्तिश्च नागेशोपाध्यायैः क्रियते। न च तदन्तविधावपि श्रुतत्वात् स्त्रियाम् इति अजादीनामेव विशेषणम् इति वाच्यम् अनुपसर्जनाधिकारेण तदन्तग्रहणस्य इव स्त्रियाम् इत्यस्य तदन्तविशेषणत्वम् इत्यर्थस्यापि बोधनात् इति नागेशोपाध्यायन पंक्तिः। अयमर्थः अत्र कश्चन प्रश्नः अस्ति। स्त्रीप्रत्ययेषु तदन्तविधिर्भवतु किन्तु श्रुतत्वात् स्त्रियाम् इति अजादीनामेव विशेषणम् पंचानाम् अजानां समाहारः इत्यत्र यः पञ्चाज इति शब्दः वर्तते अजशब्दगतस्त्रीत्वाभावः तत्र वर्तते। अतः नाम समाहारनिष्ठस्त्रीत्वेपि अजगतशब्दस्त्रीत्वाभावात् टापः प्रसङ्ग एव नास्ति इति। समाधानम् उच्यते भोः बहुकुरुचरा इत्यत्र ङीप्वारणाय अधिकारः आरब्धः। तेन अधिकारेण किं ज्ञापितम् इत्युक्ते स्त्रीप्रत्ययप्रकरणे तदन्तविधिः वर्तते इति। तेन तदन्तग्रहणम् अङ्गीकर्तव्यमेव। तद्वत् अन्योपि अर्थः तत्र अनुपसर्जनाधिकारेण ज्ञाप्यते। कोऽसौ अर्थः? स्त्रियाम् इत्यस्य तदन्तविशेषणता प्राप्ता, न केवलं तदन्तविधिग्रहणमेव किन्तु स्त्रियाम् इत्यस्य तदन्तविशेषणतापि प्राप्ता। तेन पञ्चादश इति शब्दे टा प्रत्ययः प्राप्नोति। तद्वारणाय अजादिगतस्त्रीत्वयुक्षायामेव टाप् नाम यत्र अजादिगतं स्त्रीत्वं न तु समुदायगतं स्त्रीत्वं तत्रैव टाप् भवति इत्येवं रीत्या वक्तव्यं भवति। अत्र हि इति मूले वर्तते। अत्र हि समासार्थ समाहारनिष्ठं स्त्रीत्वम् इति कौमुद्यां पंक्तिः। अत्र हि इति प्रतीकमादाय नो कौमुद्यां विद्यमानं प्रतीकमादाय समासे अजशब्दसत्त्वेपि समाहारनिष्ठं स्त्रीत्वं समुदायवाच्यं न अजशब्दमात्रवाच्यं सामर्थ्येन अजादिमात्रवाच्यस्त्रीत्वस्यैव ग्रहणात् इति भावः। पूर्वमुक्तमेव समासार्थ समाहारे एव स्त्रीत्वं दृश्यते। यतो हि विग्रहवाक्यस्मात् कथमुक्तं पंचानां पुमजानां समाहारः इति। अजशब्दार्थगतं स्त्रीत्वं तत्र नास्ति इति हेतोः अत्र तत्र टा प्रत्ययस्य न प्रसङ्गः। अत्र हि इत्युक्तम्। अत्र इत्युक्ते पंचाजी इत्युदाहरणे समासे यद्यपि अजशब्दो अस्ति किन्तु सः स्त्रियां नास्ति। पूर्वमुक्तं यतो हि पुमजानां समाहारस्य विवक्षा अत्र क्रियते। पूर्वोक्तरीत्या द्विगुसमासः भवति। येन द्विगुसूत्रेण ङी प्रत्ययः प्रवर्तते। अत्र प्रश्नः भोः अजगतस्त्रीत्वं यत्र वर्तते तत्रैव टा प्रत्ययेतर किं मानम् इति। समाधानम् उच्यते अजादि इत्यत्र लुप्तषष्ठ्यन्तत्वाश्रिणी अजादीनां सूत्रं कथं वर्तते अजाद्यतश्टाप् इति। अस्माभिः विभागः कथं क्रियते अजाद्यतः टाप् तथा न अजादि इत्यत्र लुप्तषष्ठ्यन्तं नाम अजादेः इति लुप्तषष्ठ्यन्तं तेन अयमर्थः लभ्यते इति समाधानं। नागेशोपाध्यायैः अजादिगणे केषाञ्चित् शब्दानाम् उदाहरणं प्रदर्श्यते। एवं प्रसङ्गात् वार्तिकसम्बद्धानामपि उदाहरणानि यत्र प्रदर्श्यन्ते। चटके इति क्षिपकादित्वादित्वन्न ह्रस्व इति कुत्र वर्तते? चटका ध्रुवका कन्यका इत्येवं तदेव अत्र विवर्यते। ह्रस्व इति
జ్ఞాపో సంజ్ఞా ఛందసోర్బహుళం జ్ఞాపోరితి హ్రస్వః ఇది మూలం. అసంజ్ఞాయాంతు భస్త్రా ఫలా ఇత్యేవ సంభస్త్రాది ఇతి సదచ్ ఇతి మూలాన్నయః ఇతి చ పాకకర్ణ ఇతి ప్రాప్తస్య ङीषः బాధనార్థం ఏవంచ శ్వేతఫలా త్రిఫలా ఇత్యత్ర బోధ్యం ఇది నాగేశోపాధ్యాయः. తేషాం అయమాశయः చటకశబ్దాత్ టా ప్రత్యయే కృతే అనుబంధలోపే సవర్ణదీర్ఘే చటక. అత్ర ప్రత్యయస్థాత్ కా పూర్వస్యైతి సూత్రేణ సర్వికా కారికా ఇత్యాదావివ ఇత్వం ప్రాప్తం. కథం? టా ప్రత్యయే పరే చటక ఇత్యత్ర కకార వర్తతే, కాత్ పూర్వస్య అకారస్య నమ ఇకారాదేశः ప్రవర్తతే ఇది. కింతు క్షిపకాదీనాంచ ఇది क्षिपकादिगणे ये शब्दाः पठिताः तत्र इत्थं नास्ति, तेन क्षिपका इत्येव भवति, इत्थं न भवति. एवं भस्त्रा इव वार्तिकमिदानीं भस्त्रा इव फलं यस्याः सा इत्यस्मिन् अर्थे भस्त्रफला इत्यत्र टा प्रत्ययः. अत्र ज्ञापो संज्ञा छन्दसोर्बहुलम् इत्यनेन भस्त्रा इत्यत्र आकारस्य ह्रस्वः भवति, तेन भस्त्रफला इति. असंज्ञायांतु तत्र सूत्रं कथं वर्तते? ज्ञापोः संज्ञाछन्दसोर्बहुळम् इति. असंज्ञायां वा एवं तत्र छन्दसि भिन्नेव ह्रस्वः न भवति, भस्त्राफला इत्येव भवति इति. अत्र पाककर्णपर्णपुष्प फलमूलवालोत्तरपदाच्च इति सूत्रम्. तेन सूत्रेण ङीष् प्रत्ययः यथा दासी फली शंखपुष्पी दर्भमूली इति. अतः दासी फली इत्यत्र यथा ङीष् प्रत्ययः प्रवृत्तः तद्रीत्य अत्रापि ङीष् प्रत्यये प्राप्ते संभस्त्रादिनशबिण्डेभ्यः फलात् इति वार्तिकेन तं ङेशं बाधित्वा टा प्रत्ययः विधीयते. एवं शंखपुष्पी इत्यत्र यथा पाककर्ण इत्यादिना सूत्रेण ङीष् प्रत्ययः तद्रीत्य सत्पुष्पा इत्यादावपि ङीष् प्रत्यये प्राप्ते सदच् काण्ड प्रान्तसदेकेभ्यः पुष्पात् इति वार्तिकेन टा प्रत्ययः वितः. एवं दर्भमूली इत्यत्रापि यथा ङीष् प्रत्ययः पाककर्ण इत्यादिना एवं अमूला इत्यत्रापि ङीष् प्रत्यये प्राप्ते मूलानयः इत्यनया रीत्या किञ्चित् जागृत्या श्रोतव्यं. सदच्काण्डप्रान्तशतकेभ्यः पुष्पात् संभस्त्राजनशुमिण्डेभ्यः फलात् मूलानयः इति त्रीणि वार्तिकानि यानि सन्ति, एतैः वार्तिकैः यः त्रिभिः यः टा प्रत्ययः विधीयते, अयं टा प्रत्ययः पाककर्णपर्णपुष्पफुल मूलवालोत्तरपदाच्च इति सूत्रेण प्राप्तस्य ङीषः अपवादः इति वार्तिकत्रयम् अत्र आरब्धम्. इदानीं शूद्राचा महत्पूर्वा जातिः इति वार्तिकस्य लघुव्याख्यानं क्रियते. टाप् प्रत्ययविधायकम् इदमपि वार्तिकम्. शूद्रा इति जातिवाचकः, शूद्रशब्दः जातिवाचकः. स्त्रियां शूद्रशब्दात् जातेरस्त्री विषयादयोपधात् सूत्रेण ङीष् प्रत्ययः प्राप्तः. यथा वृषली इति वर्तते, वृषल इति जातिवाचकशब्दः, तस्मात् यथा जातेरस्त्री इत्यादिना सूत्रेण ङीष् प्रत्ययः एवं शूद्रशब्दोऽपि जातिवाचकहेतोः अत्र ङीष् प्रत्यये प्राप्ते तदपवादतया इदं वार्तिकमारब्धं. तेन टा प्रत्यये कृते शूद्रा इति भवति. अत्र वार्तिके जातिः इति वर्तते, शूद्रा च अमत्पूर्वा जातिः इति. अत्र जातिः इति यः अंशः, अयम् अंशः शूद्रार्थेऽपि अन्वेति, एवम् अमहत्पूर्वरूपेऽप्यर्थेऽपि अन्वेति. कः अर्थः? शूद्रशब्दात् जातौ वाच्यायां टा प्रत्ययः भवति. महच्छब्दपूर्वकत्वे तु शूद्रशब्दात् टा प्रत्ययः न. यथा महाशूद्री, महाशूद्र इत्यत्रापि शूद्रशब्दः वर्तते, किन्तु महच्छब्दः अत्र पूर्वं वर्तते हेतोः अमहत्पूर्वा, यत्र महच्छब्दः पूर्वं नास्ति तत्रैव टाप् इत्युक्तत्वात् महाशूद्रशब्दे तु स्त्रियां टा प्रत्ययो नास्ति, किन्तु
जातेरस्त्री इत्यादिना सूत्रेण ङेशेव अत्र प्रत्ययविधौ तदन्तविधिर्निषिद्धः अतः शूद्रादेव टाप् तदन्ते महाशूद्रे तत्प्राप्तेरेव अभावे महत्पूर्वग्रहणं व्यर्थं जागृते स्मृता भोः अनेन वार्तिकेन टाप् प्रत्ययः विधीयते कस्मात् शूद्रशब्दात् टाप् प्रत्ययः शूद्रा इति प्रत्ययविधौ नाम येन विधिस्तदन्तस्य इति सूत्रेण यः तदन्तविधिः उक्तः तस्य निषेधः उक्तः समासप्रत्ययधौ प्रतिषेधः इति प्रत्ययविधौ तदन्तविधिर्नास्ति यदा तदन्तविधिर्नास्ति शूद्रशब्दादेव टाप् प्रत्ययः भवति महाशूद्रशब्दात् टाप् प्रत्ययस्य प्रसङ्ग एव नास्ति एवं स्थिते अमहत्पूर्वग्रहणम् अस्मिन् वार्तिके व्यर्थं तद्व्यर्थं सत् किं ज्ञापयति इत्युक्ते यथा अनुपसर्जनाधिकारेण स्त्रीप्रत्यये प्रकरणे तदन्तविधिर्ज्ञाप्यते पूर्वमुक्तम् एवम् अत्र वार्तिके अमहत्पूर्वग्रहेणेनापि तदन्तविधिर्ज्ञाप्यते तेन शूद्रशब्दादिव महाशूद्रशब्दादपि टाप् प्रत्यये प्राप्ते तद्वारणार्थम् अमहत्पूर्वग्रहणम् इति वार्तिकारणमाशय शूद्रा चेति एतावत्पर्यन्तं स्थूलतः अर्थः वर्णितः इदानीं शेखररीत्या शूद्रा चेति जातिलक्षणङीषोपवादः जातिश्चेद्वाच्या इत्यर्थः पञ्चशूद्री इति समाहारे जातिवाचकत्व अभावात् शूद्रशब्दार्थगतस्त्रीत्वाभावाच्च न दोषः इतः पूर्वं पञ्चाजी इत्यत्र यथा प्रक्रिया उक्ता अत्रापि तादृशी एव प्रक्रिया जातिङीषः इति नागेशस्य पङ्क्तिः नाम जातेरस्त्री विषयादयोपधात् सूत्रेण प्राप्तस्य ङीषः अपवादः कथम् अपवादो नाम येन नाप्राप्ते यो विधिरारभ्यते सदस्य बाधको भवति इति न्यायस्य स्वरूपम् अन्यथा ब्राह्मणी इत्यादाविव पूर्वमुक्तं वृषली इत्यादाविव इतिवत् शूद्रशब्दादपि ङीष् प्रत्यये कृते सति वार्तिकं व्यर्थमेव स्यात् अतः तत्सूत्रस्य अपवादतया इदं वार्तिकम् आरब्धम् शूद्रशब्दे स्त्रियां यत्कर्तृकावश्यकप्राप्तौ नाम जातेरस्त्री विषयादयोपधात् इत्येतत् कर्तृक आवश्यकप्राप्तौ ङीषः आवश्यकप्राप्तौ यो विधिरारभ्यते शूद्रा च इति विधिरारभ्यते अयं विधिः तस्य इत्युक्ते ङीषः अपवादः भवति अनया रीत्या जातेरस्त्री विषयादयोपधात् सूत्रेण विहितस्य ङीषः बाधकः अयं टाप् प्रत्ययः अत्र प्रश्नः शूद्रस्य स्त्रियां पुंयोगङीष् प्राप्नोति जातिलक्षणङीषोपवादः इति कथम् इति भोः जातिलक्षणङीषोपवादः इति भवद्भिः उच्यते वस्तुतः शूद्रस्य यतोहि गोपस्य स्त्री गोपी इतिवत् पुंयोगादाख्यायाम् इति पुंयोगादाख्यायाम् इति सूत्रेण ङीष् प्रत्ययः प्राप्नोति इति किल वक्तव्यं कथं जातिलक्षणङीष् प्राप्नोति तदपवादः इति कथम् इति चेत् समाधानं जातिश्चेद् वाच्या इत्यर्थः तेन किं जातिवाचि महत्पूर्व भिन्न शूद्रवा शब्दवाच्य स्त्रीत्वे टाप् प्रत्ययः इत्यर्थः तथा च नैव युक्तन्यायेन तद्भिन्नस्य तत्सदृशस्य च ग्रहणम् अमहत्पूर्वा इति वर्तते अमहत्पूर्व इत्यत्र न महत्पूर्व अमहत्पूर्व इति नया युक्तमिदं पदम् नैव युक्तम् अन्यसदृशाधिकरणे तथा ह्यर्थावगतिः नया युक्तं यत् पदं तत् भेदमपि बोधयति सादृश्यं बोधयति तेन अयमर्थो लभ्यते इदानीं प्रश्नः पञ्चानां शूद्राणां समाहारः इत्यर्थे तद्धितार्थोत्तरसमाहारे चेति सूत्रेण तत्पुरुष समासः विधीयते ततः संख्यापूर्वता संख्यापूर्वद्विगि द्विगुः भवति अकारान्तोत्तरपदः द्विगुः स्त्रियामिष्ट इति स्त्रीत्वे द्विगो हि ङि पञ्चशूद्री अत्र तदन्तविधिना प्रकृतवार्तिकेन टाप् कुतो नास्ति नाम पूर्वं यथा पञ्चाजी इत्यत्र अत्रापि स एव प्रश्नः तत्तुल्यमेव समाधानम् अतः यथा अत्र अजशब्दात् टाप् एवं पञ्च इत्यत्र प्राप्नोति किल समाधानं किम् अत्र समाहार एव विधीयते
न तु जातिः समुदाये जातेरभावात् नात्र टा प्रत्ययः। अस्य पाठस्य सारः एवं रीत्या भवति। प्रत्ययविधौ पञ्चम्याः युक्तत्वेन अजादिभ्यः अकारान्ता च टाप् स्यात् इत्यर्थे वर्णनीये। अजादीनाम् अकारान्त षष्ठ्यन्ततया अर्थवर्णनं कथम् इति शङ्का। अस्याः शङ्कायाः समाधानम् अत्र प्रसङ्गात् अनुपसर्जनाधिकारेण स्त्रीप्रत्ययेषु तदन्तविधिः अङ्गीक्रियते इति स्पष्टं निरूपणम्। एवं पञ्चाजी इत्यत्र टापः प्रसङ्ग एव नास्ति इति शङ्का। अस्याः शङ्कायाः समाधानं चटका क्षिपका इत्यादि सूत्रोदाहरणानाम् एवं सम्भस्त्राजन इत्यादि वार्तिकोदाहरणाञ्च प्रदर्शनं। पाककर्ण इत्यादिना सूत्रेण प्राप्तस्य नीशः अपवादत्वेन सम्भस्त्राजनशुण्डेभ्यः फलात् सदच्काण्डपराशदेकेभ्यः पुष्पात् मूलानयः इति वार्तिकत्रयम् आरब्धमिति। एवं शूद्रा च महत्पूर्वा जातिः इति वार्तिकस्य व्याख्या अमहत्पूर्वग्रहणेन तदन्तविधेः ज्ञापकता इत्येवमाद्याः अंशाः विस्तरेण प्रस्तुताः इति शम्।